महर्षयः सप्त पूर्वे चत्वारो मन्वस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः। एताम विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्प्येन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावसंवित्ताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजन्ति प्रीतिपूर्वकं ददामि